इति तस्याः गुरुभिः उच्यते। प्रथमपर्यायो अस्तु द्वितीयपर्यायो अस्तु विना भीतं यतः सर्वे अपि अस्मदीयाः इत्येव एककुटुम्बिनः जनाः अत्र विराजन्ते इति मत्वा विना भीतिं विना संकोचं विना संशयं वदतु। अपि च एवं मन्तव्यम् अस्माभिः वक्तव्यः अंशः बहूनां अपरिचितः विषयः इत्यपि चिन्तयन्तु, चिन्ता नास्ति। अतः एतादृशाः विषयाः भवद्भिरेव अत्रैव भवतीभिः अथवा भवद्भिः पठ्यन्ते। महान् प्रमोदः, कृपया अत्र आगत्य स्थित्वा अत्र उपविश्य वाक्यार्थं कुर्वन्तु। अस्माकमपि प्रथमपर्याये एव अत एव श्रोतुमपि उत्सुकता अस्ति। किं भक्तिसूत्रमिति किम् उच्यते तत्र इति। यथा वेङ्कटेश्वरशास्त्रिणः यथा अकुर्वन् एवं तेषां शिष्याः अपि सदृशाः महाभागाः एवं कार्यरताः तस्मिन् कार्ये रताः वर्तन्ते। नाम गुरूणां सम्प्रदायः रक्षणीयः इति पठनपाठनपद्धतिः रक्षणीया इति तेषां मनसि अभिप्रायः अस्ति। एषः अपि अभिप्रायः अभिनन्दनीयः एवं सर्वस्मिन् वत्सरे एवमेव इतोपि अधिकतया शिष्यान् आनीय एवं रीत्या वाक्यार्थं कारयन्तु। अयं विशिष्टः विषयः। एवमेव वृद्धिः भवतु इत्यपि मच्छिष्या अप्येवं कुर्युः विशेषो वक्तव्यः। सर्वे वेदान्ते गुरोसकाशात् वेदान्तेव पठितवन्तः पठन्ति सन्ति। ते स्वाम्यादिनां सन्ति, ईश्वरसन्ति सन्ति, वेदान्ते एव पठन्ति। परन्तु बुद्धिः अयं नियमं दत्तः। स्त्रीभिः अत्र स्त्रिया कार्यं चेत् तत्र वेदवाक्यं साक्षात् उक्त्वा वाक्यार्थवर्तनं न कर्तव्यम् इति सम्प्रदायः आसीत्, अस्ति च। अन्येषां तत्र क्लेशो माभूत्। अस्यां सभायां तत्र सीमोल्लङ्घनं कृतम् इति चिन्ता मास्तु इति कृत्वा काव्येषु अस्ति काव्यरता मीमांसापि पठितवती। परन्तु तत्र विचारं न करोति। तत्र शास्त्रान्तरे तेषां प्रवेशः अस्ति। अत्र सभामेव परिपालने इति कृत्वा अस्माभिः विचिन्त्य अत्र एतादृशविषयाः दीयते इत्येव। तु बहुकालं तत्र वेदान्ते एव पठितवती। वेदान्ते एव रताः सर्वे। मध्ये तन्त्रशास्त्रे यदा पूजा क्रियते चेत् किमर्थम् एतत् कर्तव्यम् इति जिज्ञासया तत्र औत्सुक्येन किञ्चित् तर्हि गुरुभिः पूजासम्प्रदायः तत्र मूलग्रन्थाः मूलतन्त्राः पाठिताः सर्वत्र सन्ति। अत्र सभानियमः अत्र परिपालनीयते कृत्वा यद्यपि अन्यत्र ते प्रायेण वेदान्ते एव तेषां तत्र रुचिरस्ति। परन्तु शास्त्रान्तरेषु इत्युक्ते गुरुभिः कृतम् इति तत्र एवं परिपालनः अस्माभिः तादृशसीमोल्लङ्घनं न कर्तव्यम् इति भक्तिसिद्धान्ते काव्ये इति अस्माभिः वेदान्तस्य इदमपि अयमपि विषयः वेदान्तस्य अंशः एव सम्बद्धः एव सब्रह्मविद्यां सर्वविद्या प्रतिष्ठाम् इति एवम्। अतः या विद्या भवद्भिः अत्र प्रस्तूयते सापि ब्रह्मविद्या एव। तत्र किं प्रस्थानत्रयं माभूत् सः अन्यः विषयः। परन्तु वेदान्तसम्बद्धः तत्र चर्चा भवति। षड्दर्शनेषु कुत्रान्ते भवति इति चर्चा भवति। एवं सः अतः अयं सम्प्रदायः परिपालनीयः। विदुषाम् अस्मिन् सन्ध्यासमये
किम् उत्साहदायकः अयं विषयः। ये अत्र श्रोतुम् उपस्थिताः भवन्ति तेषां भाग्यविशेषः इति अहं चिन्तयामि। इदमेव अस्माकं स्वग्रामः भवेत् चेत् वयमपि कदाचित् गच्छामः स्म। अत्र तु एवं नास्ति, अतः श्रोतुम् अवकाशः दत्तः अस्माकम्। अतः येषाम् उपस्थितिः अस्ति अवश्यं ते सर्वे भाग्यशालिनः इति अहम् अन्यथा किं भवति, अन्यत्र कुत्रापि एतादृश अवकाशः एव न लभ्यते। एतादृशविषयं श्रोतुम् अवकाशः एव न लभ्यते। प्रातरारभ्य सायंपर्यन्तं वेदान्तशास्त्रे, व्याकरणशास्त्रे, न्यायशास्त्रे अथवा पूर्वमीमांसायाम् इदं वाक्यार्थः। तदपेक्षया अयं विशिष्टा कार्यं शैली आदृता। तत्र किम् आलोच्य गौडशास्त्रिभिः इयं रीतिः आदृता इति तस्मिन् काले आश्चर्यं जायते स्म अस्माकं। किमर्थं तन्त्रविद्या, उपासनविद्या, स्त्रीणाम् आह्वानं ताभिः कार्यते किमर्थम् इति अस्माभिः न ज्ञातं तस्मिन् काले। इदानीं पश्यन्तु बीजावापनं कृतम्। आश्चर्यस्य इदमपि कारणं कदा समयः लब्धः व्याकरणं भवति, शास्त्राणि भवति, न्याये कुत्रचित् विषयम् आनयन्ति ते उपाधिः चातुर्विद्यं कथं भवति इति ते एकदा पृष्टवन्तः। कथम् उपाधिः किम् उदाहरणं स्वीकृत्य समन्वयः कर्तव्यः कुत्र स्तः अन्तः वर्तमानः विषयः एवं विषयं स्वीकरोति स्म। आवाभ्य तत्र किं पठितं शोलगिरिग्रामे गुरुणां समीपे कश्चन न्यायविषयः दिनद्वयं वा ते उषितवन्तः तत्र शोलगिरिग्रामे गौडशास्त्रिणः तत्र। तदानीम् अहं तत्र आसम्, किञ्चित् पठितं तत्र एतेषां अहमपि पठितवान्। तदानीं गुरुणा सकाशे मया उक्तम्, अयम् यः भागः पठ्यते सः मम नूतनः विषयः, एतेषां कारणादेव मम अवकाशः लब्धः इदानीं श्रोतुम् इति गुरुणा समीपे मया उक्तं। ते हसितवन्तः गुरवः। अहसं ते सत्यम् उक्तं मया इति एवम् अभिप्रायेण। एवं रीत्या विशिष्टान् विषयान् चित्वा ते पृच्छन्ति स्म। तान् विषयान् दिनत्रयं वा दिनचतुष्टयं वा दिनपञ्चकं वा उच्यते किल। अतः तस्मिन् समये किं पठनीयं, कीदृशः विषयः पठनीयः इति चित्वा आगच्छन्ति स्म। तादृशविषयान् ते अधीतवन्तः। तैः साकं मया मम एकस्मिन् वत्सरे अवकाशः लब्धः, अवाभ्यां सह पठितम् अहं प्रबोधः। एवं गुरूणां विषये यत्र कुत्रापि सन्दर्भः आगच्छति चेत् अहं समयं न परिपालयामि। समयः नैव ज्ञायते, एवमेव गच्छति। एवं रीत्या वाक्यार्थं कर्तुम् उत्साहिनः सन्ति, परन्तु तान् अदृष्ट्वा मयैव एवं भाष्यते। एवं गौडशास्त्रिणां विषये अपि एवं मनः किम् उत्साहं मनसि उत्साहः वर्धते। नाम एतेषां प्रज्ञा तादृशी अस्ति, बहुविधप्रज्ञा इति। बहुविधप्रज्ञा, एतादृश बहुविधप्रज्ञानतः अन्ये के सन्ति वा इत्यत्र एतावत्पर्यन्तं नैव लब्धम्। एतत् पण्डितसदृशः पण्डितः इत्युक्तौ किञ्चित् वक्तुं शक्यते, परन्तु आङ्ग्लविद्यायां एतावान् महाशयः विद्वान् संस्कृतविद्यायां तत्रापि शास्त्रविद्यायां तत्रापि अद्वैतसिद्धौ सर्वाधिकनिष्ठाः दत्ताः जनाभिप्राये। तादृशमहानुभावाः तेषां स्मरणमपि अस्माकं भाग्याय कल्पते, न केवलं शिष्याणां भवताम् अस्माकं सर्वेषामपि भाग्याय कल्पते।
अवकाशः ईदृशः संवत्सरे दिनत्रयम् अत्र उष्यते स्थीयते तेषामपि स्मरणाय किञ्चित् अवकाशः लभ्यते। बहु क्षणं तत्र भवद्भिः एवम् उक्तम् इति अहं स्मरामि। तैः सह वेङ्कटेश्वरशास्त्रिभिः सह मया तिरुपतिमध्ये परीक्षा लिखिता। मया तिरुपतिमध्ये वेदशास्त्र परीक्षा इति आसीत्। तत्र व्याकरणशास्त्रे मया कृतः, तैः न्यायशास्त्रे परीक्षा कृता। उभाभ्याम् एकत्र स्थित्वा परीक्षा लिखिता वत्सरद्वये। तैः उत्तीर्णता प्राप्ता, मया उत्तीर्णता प्राप्ता, साधनविषयः। तैः तदात्रे मिलित्वा तिरुपति उपरि पद्भ्यां गतवन्तः। तदा ते बहु चमत्काररूपेण भाषणार्थं कृतवन्तः आसन्। एतैः सर्वम् एवं रीत्या अनुबन्धः प्राप्तः। एकवारं चेन्नैनगरं प्रति गत्वा कतिचन दिनानि अत्र स्थातव्यानि। किञ्चित् शास्त्रं, किञ्चित् वेदान्तशास्त्रे कश्चित् ग्रन्थे वेदान्तप्रभाषायां कश्चन श्रवणः क्रियते मया। तत्र गुरवः सन्ति मणिग्राडिसंस्थानः, महेश्वरमहाभागाः। एतेषां सकाशे दर्शनीयं किञ्चिदस्ति। कुत्र स्थातव्यम् इति चिन्तितं मया। एतेषां गृहे एव स्थातव्यम् इति 4 दिनानि वा 5 दिनानि वा सा महाभागा प्रतिदिनं प्रातः मध्याह्ने रात्रौ यत् आवश्यकं तत् सर्वं सज्जीकरोति स्म। नाम अहं तेषां सदस्यः नाम पंडितानां विषये एवं वेङ्कटेश्वरशास्त्रिणां शिष्याणां विषये कियती श्रद्धा, कियान् अभिमानः, कियत् प्रेम वात्सल्यम् अस्ति इत्यपि ज्ञायते। तत्र एतादृशं वात्सल्यं पूर्वेषां पण्डितानां मनस्सु वर्तते स्म। यथा अस्माकं गुरवः तेषां मनस्सु एव वर्तते स्म। एवमेव शिष्याणाम् उपरि एवं प्रेम आसीत्, तेषां वात्सल्यम् एवम् आसीत्। बहुविध सद्गुणसम्पन्नः, सद्विद्यासम्पन्नः, सद्गुणसम्पन्नः, सच्छीलसम्पन्नः महानुभावः। नाम गणयितुम् एतादृशः अन्यः एवमस्ति, गणयितुं कोऽपि नास्ति। कालिदासः प्रमोदः अस्मिन् शुभदिने एकवारं स्मरणमपि अस्माभिः कृतं। इदानीं इदानीं समयः नास्ति इति मा चिन्तयन्तु। यावान् समयः आवश्यकः तावान् इदानीं वयम् एतदर्थमेव आगतः। एतदर्थमेव इदानीं भोजनादिकं लभ्यते, तत् कुर्मः। सर्वत्र प्रतिदिनं लभ्यते। गृहे भोजनं न कुर्मः वा? कुर्मः। एतादृश विशिष्टं भोजनम्, आहारः, यत् मनसः शरीरस्य च उपकारं करोति, तादृश आहारः अत्रैव लभ्यते। अतः विना संकोचं वदतु, चिन्ता। எவ்வளவு நேரம் பேச முடியுமோ எடுத்து इदानीम् अत्र यदि भवन्तः एवमेव शृण्वन्ति चेत् रात्रौ 8:00 वा 7:30 भविष्यति। एवं मास्तु। इदानीं श्रीगुरुभ्यो नमः। आनन्दाश्रुविरातनोति पुलकं नैर्मल्यदश्चादनं वाचा शङ्खमुखे स्थितैश्च जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावनापर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति। भक्तिसिद्धान्तः अस्माकं देशे वेदेषु उपलभ्यते। दुर्गां देवीं चरणम् अहं प्रपद्ये, सद्यो जातं प्रपद्यामि इत्यादिषु श्रुतिषु भक्तेः स्वरूपः प्रपत्तिः उक्तमस्ति। प्रह्लादस्य चरित्रम् इव भक्तानां चरित्रं पुराणेषु कथितं भवति।
भक्तिग्रन्थाः बहवो सन्ति। तेषु मध्ये श्रीमद्भागवतमेव महत्त्वपूर्णग्रन्थः इति प्रसिद्धिरस्ति। श्रीमद् शङ्करभगवत्पादाचार्य विरचिता शिवानन्दलहरी इति प्रसिद्धं स्तोत्रं च भक्तिप्रकरणग्रन्थं च श्रीमधुसूदनसरस्वती श्रीचरणैः विरचितं भगवद्भक्तिरसायनम् इति ग्रन्थः प्रसिद्धविष्णुभक्तिग्रन्थः। तिरुविसैनल्लूर् श्रीधर अय्यावाळ् विरचिता आख्याषष्ठी, दयाशतकं, स्तुतिपद्धति, जम्बुनाथाष्टकं, शिवभक्तिकल्पलतिका, शिवभक्तलक्षणं, दोषपरिहाराष्टकम् इत्यादि ग्रन्थाः प्रसिद्ध शिवभक्तिग्रन्थाः। भक्ति इति अनुरक्तिः, प्रीतिविशेषश्च। भक्तिरेव मोक्षसाधनम् इति भक्तिसिद्धान्तस्य तात्पर्यम्। भक्तिः इति भक्तिसिद्धान्तस्य तात्पर्यं। भक्तिसिद्धान्तः वेदान्तस्य षड्दर्शनात् भिन्नमोक्षसाधनम्, किन्तु भक्तिसिद्धान्तः वेदान्तस्य अवान्तरभेदः इति वक्तुं शक्यते, अथवा योगशास्त्रस्य भेदः इति वा स्यात्। नारदभक्तिसूत्रं, शाण्डिल्यभक्तिसूत्रं च भक्तिसिद्धान्तस्य आधारभूतग्रन्थौ। नारदभक्तिसूत्रं न व्याख्यानसापेक्षं, तत् सुलभं रसवत्। तत्र विचारे आवश्यकता नास्ति। तत् 84 सूत्रेषु भक्तेः स्वरूपं, प्रयोजनं, फलं च कथयति। शाण्डिल्यभक्तिसूत्रे प्रमाणप्रमेयविचाराः सन्ति। तत्र 3 अध्यायाः सन्ति। प्रति अध्यायैः 2 आह्निके स्तः। आहत्य 100 सूत्राणि सन्ति। अस्य हि अनेकानि व्याख्यानानि सन्ति। तेषु मध्ये श्री स्वप्नेश्वराचार्य विरचितं व्याख्यानं, श्री नारायणतीर्थ विरचिता भक्तिचन्द्रिका प्रसिद्धौ। श्री नारायणतीर्थ विरचिता भक्तिचन्द्रिका नातिप्राचीना। तत् श्रीमद् भागवतम् उदाहृत्य व्याख्यानं कृतं। श्री स्वप्नेश्वराचार्य विरचितं भाष्यं तु प्राचीनं। तत् श्रीमद्भगवद्गीता, विष्णुपुराणं च उदाहृत्य व्याख्यातं। तस्मिन् सिद्धान्तसाधकयुक्त्योऽपि प्रतिपादिताः सन्ति। ज्ञानादेव कैवल्यम् इति वेदान्तमतम्। किन्तु सोपाधिकभ्रमस्थले ज्ञानं न भ्रमं निवर्तयति। स्फटिकसमीपे स्तः जपाकुसुमस्य रक्तः स्फटिके भासते इति अस्माकम् अनुभवः। स्फटिके रक्तिमा नास्ति इति ज्ञानमस्ति, किन्तु अनुभवस्तु भिन्नः भवति। तस्मात् ज्ञानं न साक्षात् भ्रमं निवर्तयति। एवमेव ज्ञानात् न मोक्षः प्राप्यते। भक्त्या प्राप्त ईश्वरानुग्रहमेव मोक्षं साधयति इति अत्र सिद्धान्तः। एवं विचारे कृते भक्तेः स्वरूपं, साधनानि, प्रयोजनम् इत्यादि निर्णीयन्ते। तस्मात् अतातो भक्तिजिज्ञासा इति विचारः प्रस्तूयते अस्मिन् शास्त्रे। श्री स्वप्नेश्वराचार्य विरचितेन भाष्यानुसारेण यथाशक्ति प्रथमसूत्रस्य अर्थम् अहं निवेदयामि। अतातो भक्तिजिज्ञासा इति प्रथमसूत्रस्य अर्थं संक्षेपेण वक्ष्यामि। अत इति अधिकारार्थः। अत इत्यस्य तस्मात् इति अर्थः। भक्तिः इति परमेश्वरा अनुरक्तिरूपा इति उपरि सूत्रात्। जिज्ञासपदस्य अर्थः विचारः इति लक्षणया उक्तमस्ति।
अतः शब्दस्य अधिकारार्थः न आनन्तर्यम् इत्यर्थः। भक्तिः न स्वाध्यायाध्ययनम् आकाङ्क्षति, न समाधिसम्पत्तिः आकाङ्क्षति। तेन भक्तिः कः आकाङ्क्षति इति चेत् केवलं मुमुक्षुत्वमेव। मुमुक्षुत्वमेव। तस्मात् अतः शब्दस्य न आनन्तर्यम् इत्यर्थः। अतः शब्दस्य न आनन्तर्यम् इत्यर्थः। मुमुक्षामात्रस्य भक्ति अधिकारत्वात्। अतः शब्दः मङ्गलार्थोऽपि नास्ति, तद् उच्चारणमात्रस्य मङ्गलत्वात्। तस्मात् मुमुक्षुना विचारः कर्तव्यः इत्यर्थः। जिज्ञासया विचारः आक्षिप्यते। भक्तिस्तु परमेश्वर अनुरक्तिरूपा। इयं भक्तिः न कृतिसाध्या यथा धर्मः, न वा ज्ञानविषयः यथा ब्रह्म। तर्हि विचारस्य किम् आवश्यकता इति चेत् भक्तिविषये अन्यैः कृत कुतर्कनिवृत्तिरेव विचारस्य फलं। कथमिति वक्ष्यामि। भक्तेः कारणद्वयमस्ति। एकं कारणं पूर्वसुकृतं, द्वितीयं तु ऐहिकम्। अस्मिन् जन्मनि क्रियमाणा गौणभक्तिः। गौणभक्तिः नाम या पराभक्तिः नास्ति सा गौणभक्तिः। अस्मिन् जन्मनि क्रियमाणा गौणभक्त्या पराभक्ति उत्पद्यते इति शास्त्रसिद्धम्। एवं चेत् कदाचित् संशयो भवति। संशयस्य कारणं तु अन्यैः कृत कुतर्कमेवं स्यात्। नेयं भक्तिः न वा भक्त्या मुक्तिः स्यात्, कारणान्तरेण मुक्तिः भवति, न मोक्षसाधनं भक्तिः, न उत्तमविषया भक्तिः इत्यापि केचित् वदेयुः, बहु वदेयुः। तेन भक्तिः नश्येत। तन्मा भूत् इति कृत्वा भक्तिविचारः कर्तव्यः इति अस्य सूत्रस्य अर्थः। एवं विचारे कृते भक्तेः स्वरूपं किम् इति सम्यक् ज्ञातुं शक्यते। का नाम गौणभक्तिः, का नाम पराभक्तिः, कः परमात्मा, तद्विषया कथं भक्तिः भवितुमर्हति, तत्र कथं प्रीतिः उत्पादनीया इति निर्णीयन्ते। एवं चेत् येन केनापि विचाल्यमानोऽपि विचार्य निर्मित भक्तितत्त्वज्ञस्य भक्तेः अविचालिता भवति। यदि भक्तिः अविचालिता भवति तत् क्रमेण पराभक्तिर्भवति। परया भक्त्या मोक्षं प्राप्यते। एतदर्थम् उपोधातरूपेण अस्मिन् शास्त्रे विचारः प्रस्तूयते। तत् प्रदर्शनार्थं तु इदम् आदिमं सूत्रम् अथातो भक्तिजिज्ञासा इति अहं विरमामि। सम्यगस्ति। तत्र फुल् कान्फिडेन्स् तत्र मुखे कुत्रापि भीतिर्वा अग्नोपर्यायः दृश्यते वा इति स्त्रीषु इदानीम् अद्यतनकाले योगिन्यः स्त्रियः प्रवचनानि कुर्वन्ति। भक्तजनान् उद्दिश्य प्रवचनानि कुर्वन्ति। तेषां आगामिकाले एवमेव प्रवचनं कर्तुं शक्नुयात् समर्था भवति। एवं संस्कृतभाषायां न, अन्यस्यां भाषायां भवतां किं तमिळ् भाषा, अपि च आर् यु English also? Continent English also. You can fluently speak in English. Yes. Once you have to listen to her English lecture also. Once. How you present a lecture in English? How you attract the audience, especially who are interested in bhakti? How you attract the
audience. That also once you have to want to know. Next time in this meeting, along with Sanskrit lecture, it's just like a lecture, Sanskrit lecture, just like a great Sanskrit scholar, how he presents his subject fluently with a lot of confidence, with no obstacles, no fear. Just like she also presented her lecture in Sanskrit. Interesting how this all this credit goes to his Giridhar Shankar. So we have to, yes, that is there. Otherwise, how you can get this knowledge, obtain this kind of knowledge, and how you are able to teach your disciples on this subject. This is only because of this anugraha. Now it is clear how his anugraha upon Sishyas works. It itself an evidence. It itself an evidence for his all his efforts during his life. Whether he took rest in his life, that is doubtful. When he had taken the rest, he showered his grace on his disciples, and he made, first of all, he made all his disciples get the interest in the subject. Correct. Yesterday we had listened to that